वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् सर्वेषां स्वागतम्। अद्य वयम् अनुनासिकसन्धिविषये किञ्चित् अभ्यासं कृत्वा तदनन्तरं सन्धीनां पुनरावर्तनं कुर्मः। एकनिमिषम्। ततः पूर्वम् अद्य अत्र किञ्चित् विषयं ज्ञातव्यमस्ति। अत्र माहेश्वरसूत्राणि तदनन्तरं वर्णोत्पत्तिस्थानानि तेषां विषयम् अद्य आवश्यकं भवति इति कारणात् वयम् एकवारं पठामः। काञ्चन महोदय भवती एकनिमिषं। लक्ष्मी महोदय भवती माहेश्वराणि सूत्राणि पठतु। आं महोदय। आई उन ऋलृक् ए ओं ऋलृक् ऋ नास्ति लृ ल ओके ऋलृक् ए ओं ऐ ए ओं ओंग ऐ औं औच् हयवरट् लं नमगणनं झभैं घडब्दश् जबगडदश् खपच्छठ थच ठथौ खपै शशसर् शशसर् हल् इति माहेश्वराणि सूत्राणि। तो अत्र खप चटथ चटत इति भवति। अस्तु, इदानीं काञ्चन महोदय भवती वर्णोत्पत्तिस्थानानि एकवारं पठतु। आं महोदय। अकुहविसर्जनीयानां कण्ठः इचुयशाणां तालु ऋटुरषाणां मूर्धा लिटुलसानां दन्तः उपपद्मानीयानाम् ओष्ठौ नमगणनानां नासिका च एतयोः कण्ठतालु ऐतोः कण्ठतालु ऐतो कण्ठतालु ओत औतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिका अनुस्वारस्य। धन्यवादः। वयम् अत्र अद्य अनुनासिकसन्धिः इत्युक्ते किम् इति पश्यामः। ततः पूर्वम् अनुनासिकः इत्युक्ते कः? प्रशान्त् महोदय भवान् वदति वा? अनुनासिकः इत्युक्ते which are nasal sounds. What is it? वयं यथा वर्णमालां पठितवन्तः तस्मिन् समये अनुनासिकविषये किञ्चित् ज्ञातवन्तः। किमपि स्मरति चेत् वदतु। स्मरति वा? के वर्णाः अनुनासिकाः इति उच्यन्ते? No. The last one. Ana, ana, na, ma, and anga. वर्ग पंचमाः सर्वे वर्गीयव्यञ्जनानि वयं जानीमः। तत्र वर्गपञ्चमः फिफ्त् कालम् सर्वे अनुनासिकः इति वदामः। अनुनासिक ञम् इति क क ग ग ङ च च ज ज ञ ट ट ट ट ण न म ते सर्वे अनुनासिकवर्णाः। वर्गे अन्ते वर्णः ते सर्वे वर्णाः एव। अत्र पञ्चमवर्ण वर्गीय पञ्चमवर्णः पञ्चमाः अनुनासिकाः।
पञ्चमे स्तम्भे ये वर्णाः सन्ति ते एव अनुनासिकः इति वदामः। तस्मिन् विषये अग्रे किञ्चित् पश्यामः। काञ्चन महोदय, भवती किमपि अधिकं जानाति वा? न महोदय, गतकक्षा अहं न आसीत् तत्। चिन्ता नास्ति। सो अनुनासिकः इत्युक्ते अनुनासिकः, अनु इति पूर्वम् अस्ति, नासिकः इत्युक्ते अनुगतः नासिकः इत्युक्ते मुखं प्लस् नासिकया, मुखसहितनासिकया उच्चार्यमाणः वर्णः अनुनासिकः इति वदामः। सो वयं वर्णोत्पत्तिस्थानानि वयं पठितवन्तः। क वर्गः इत्युक्ते कण्ठे एव उत्पत्तिस्थानं भवति। च वर्गः, एकनिमिषं प्रदर्शयामि। च वर्गाणां तालव्यः इति वदामः। एकनिमिषम्। अत्र क वर्गाणाम् उत्पत्तिस्थानमस्ति कण्ठः। So while pronouncing ka, when you keep your finger here and see, you will see the vibration. Ka varnanam utpattisthanam kantaha. Cha varnanam utpattisthanam talu. Talu ityukte dantasya पृष्ठभागः यदस्ति तदेव तालु इति उच्यते। पैलेट् इति वदामः खलु तद्। ट एतेषाम् उत्पत्तिस्थानम् अस्ति मूर्धन्यः इत्युक्ते so the roof of the tongue. तेषां वदनसमये जिह्वा उपरि गच्छति, उपरि गत्वा मूर्धन्यप्रदेशं स्पृशति। तत्कारणात् एव मूर्धन्यवर्णाः इति वदामः। त वर्गीयवर्णानाम् अस्ति दन्त्याः इति वदामः। प वर्णानां प वर्गस्य ओष्ठौ इति वयं जानीमः। सो प्रत्येकस्य वर्गस्य उत्पत्तिस्थानं भिन्नं भवति। कण्ठः, तालु, मूर्धन्यः, दन्त्यः, ओष्ट्यः इति। अत्र पश्यामः चेत् क, ख, ग, घ, ङ सर्वेषां वर्णानाम् उच्चारणसमये कण्ठस्थाने किञ्चित् चलनं भवति। वर्गपञ्चमः यत् अस्ति ङ, तस्य उच्चारणसमये कण्ठः तदनन्तरं नासिका द्वयोः अपि प्रयोगेन एव ङ इत्यस्य उच्चारणम् अस्माभिः कर्तुं शक्यते। क, ख, ग, घ इत्यादिषु समये केवलं कण्ठस्य स्थाने एव चलनं भवति। ङ वर्गपञ्चमस्य विषये कण्ठः तदनन्तरं नासिका, मुखसहितनासिकया सह उच्चार्यमाणः वर्णः एव अनुनासिकः इति वदामः। अत्र ङ इत्यस्मिन् स्थाने तालु प्लस् नासिका द्वयोः प्रयोगः भवति। न इत्यस्मिन् उच्चारणसमये मूर्धन्यप्रदेशं तादृशं नासिका द्वयोः अपि प्रयोगः भवति। न इत्यस्य स्थाने दन्तः तादृशं नासिका द्वयोः अपि प्रयोगः भवति। तादृशं म इत्यस्य स्थाने ओष्ठः तादृशं नासिका द्वयोः अपि प्रयोगः भवति। तत्कारणात् एव मुखसहितनासिकया सह उच्चार्यमाणाः वर्णाः सर्वे अनुनासिकाः इति वदामः। सो यत्र यत्र नासिकायाः प्रयोगः अपेक्ष्यते तद् अनुनासिकवर्णः इति उच्यते। अत्र क, ख, ग, घ इत्यादि सर्वेषां स्थानं मुखम् इत्युक्ते कण्ठः, तालु, दन्त्यः, ओष्ठः, मूर्धन्यः सर्वेषामपि ग्रहणं मुखम् आस्यम् इति वदामः। तत्र प्रत्येकस्य वर्णस्य तेषां स्थानमेव भवति। किन्तु पञ्चमवर्गस्य उच्चारणसमये तत्तत् प्रदेशस्य स्थानं तादृशं नासिका द्वयोः अपि प्रयोगः क्रियते इति कारणात् एव अनुनासिकः इति वदामः। एतत् पृथक् वर्णः नास्ति। इट्स् नाट् अ डिफ्रेण्ट् वर्ण, आल् द वर्णास् वी नो। माहेश्वरसूत्रे वयं यत्किमपि वर्णाः पठितवन्तः ते एव, किन्तु यत्र यत्र नासिकायाः उपयोगः अस्ति तत्र अनुनासिकः इति वदामः। सो वर्णाः द्विधाः, अनुनासिकः, अननुनासिकः, न अनुनासिकः, अननुनासिकः इति अत्र समासः। इट् इस् आल्सो काल्ड् अस् निरनुनासिकः। सो बेस्ड on the ucharana sthana, we are broadly classifying as anunasika and ananunasika. So इदानीं वयं पश्यामः के वर्णाः अनुनासिकाः। इदानीं वयं स्वरान् पश्यामः चेत्
वयं स्वरस्य भेदान् जानीमः खलु। लक्ष्मी महोदय भवती जानाति वा? न स्वरविषये के भेदाः सन्ति? अन्ये कोऽपि दीर्घ दीर्घ ह्रस्व ह्रस्व दीर्घ प्लुत इति अस्ति खलु। तादृशं स्वरेषु अपि अनुनासिकः अननुनासिकः इति भेदः अस्ति। वयं स्वरविषये ह्रस्वः दीर्घः प्लुतः इति भेदः अस्ति। तदनन्तरम् उदात्त अनुदात्त स्वरितः इति यत्र वेदोच्चारणं वेदपारायणं भवति तत्र पश्यामः चेत् उदात्त अनुदात्त स्वरित इति इंटोनेशन् इति वदामः खलु। उच्चारणसमये the pitch varies. So based on that there are 3 categories: hrasva, dirgha, pluta, udatta, anudatta, swarita, and anunasika, ananunasika. So each and every swara has this 8 categories. So all the swaras, they have anunasika as well as ananunasika. So hrasva has anunasika. This is the ananunasika this is anunasika iti bhavati. Atra uchcharana samaye iti bhavati. Atra uchcharana samaye iti nasikayaha उपयोगम् अपि अत्र भवति. एतदेव अनुनासिकः इति वदामः. एतत् सर्वेषु स्वरेषु भवति. स्वरेषु एतत् प्रभेदः अस्ति एव. सर्वेषु स्वरेषु एतादृशं ह्रस्व दीर्घ प्लुत उदात्त अनुदात्त स्वरित अनुनासिक अननुनासिक इति भेदः अस्ति. So all the swaras have this anunasika as well as the ananunasika counterpart. इदानीं स्पष्टं वा? किमपि प्रश्नाः सन्ति वा अत्र? महोदय When you say all, वदतु महोदय. महोदय नमस्ते. नमस्ते. This o is ananunasika, o is anunasika. So ikara, how it happens? I u तादृशं सर्वत्र भवति. तादृशं वयं लौकिकसंस्कृते एतत् वयं द्रष्टुं न शक्नुमः. एतत् अनुस्वार वयं इदानीं सर्वे अपि अष्टाध्यायीं दृष्टवन्तः खलु. तत्र पश्यामः चेत् मूलधातुः इति अस्ति. अत्र पश्यतु. वदि इति अत्र उपरि चन्द्रबिन्दुः अस्ति. दृश्यते वा? तत्र मूल वन्द् इति सामान्यरीत्या वयं धातुरूपम् इति वदामः. तस्य मूलरूपम् अस्ति वदि. अत्र उच्चारणसमये अनुनासिकः अत्र इत्युक्ते अत्र ति तकारात् अनन्तरम् इकारः अस्ति. तत् इकारः अनुनासिकः इति अर्थः. वदि. वदतु महोदय. वदि. वदि वदि इति भवति. अत्र नासिकाय इ अनन्तरं नेसल् सौण्ड् भवति. अत्र व अ तकारः इकारः तदनन्तरं यत् इकारः अस्ति तस्य अनुनासिकः अस्ति. So this is available only in the dhatu pata. Original dhatu pata has this form. So based on this they decide lot of factors like atmanepati, parasmepati, lot of things happen based on this anunasika and udatta anudatta swarita, which we don't use locally. वयं लौकिकसंस्कृते एतस्य प्रयोजनं न भवति, किन्तु व्याकरणे बहु प्रयोजनं भवति. सो अत्र अनुनासिकः अस्ति एव. वयं गम् ल इति पद गम् इति धातु पश्यामः चेत् गम् ल इति भवति. अत्रापि पश्यतु गम् ल लिकारात् अनन्तरं लिकारात् उपरि लिकारः यत् लिकारः अस्ति सः अनुनासिकः. सो तादृशं भेदः अस्ति. प्रशान्त् महोदय भवान् किमपि पृष्टवान् खलु? It's clear now. क्लियर्. किमपि प्रश्नाः सन्ति वा? सर्वेषु स्वरेषु एषः प्रभेदः अस्ति एव. सो सर्वे स्वराः अनुनासिकरहितः अनुनासिकसहितः इति द्विविधः भवति. इदानीं व्यञ्जनस्य विषये वयम् आगच्छामः. व्यञ्जनस्य विषये के अनुनासिकाः? अत्र पश्यामः चेत् ञम् इति यद् वयं माहेश्वरसूत्रेषु पठितवन्तः. ञम् इति सप्तमं सूत्रमस्ति खलु. ञम् ञम ङ णम् इति अत्र पञ्चमस्तम्भे ये वर्णाः सन्ति तेषां ग्रहणं ञम् इति प्रत्याहारे भवति. इत्युक्ते सर्वे पञ्चमवर्णः ञ म ङ ण णम्. सो वर्गपञ्चमानां ग्रहणं ञम् इति प्रत्याहारे भवति. ते सर्वे अनुनासिकाः, नित्य अनुनासिकाः. इत्युक्ते तेषाम् उच्चारणं नासिकया विना न भवति.
न इति यदि वदामः तत्र कण्ठस्य प्रयोगः अपि अस्ति, नासिकायाः प्रयोगः अपि अस्ति। न इति यदि वदामः तत्र मूर्धन्यप्रदेशे अपि चलनं भवति, नासिकायाः अपि प्रयोगः अस्ति एव। इति कारणात् ञम ङ ण न पञ्चवर्णानां नित्य अनुनासिकत्वं भवति. Without the nasal sound, it's not possible to pronounce this Varga Panchama. Other letters are not like that. Ka iti vadamaha chet only throat. Pa iti vadamaha chet only oshtaha. Kintu ma iti yadi vadamaha, you can try practicing ma iti vadamaha chet. Ma iti oshtasya prayogaha api bhavati, nasikayaha prayogaha api bhavati. So ete panchavarnaha nitya anunasika varnaha. Tadanantaram yavalaha. यवल इति वर्णाः सन्ति खलु, ते अपि तत्र द्विविधं भवितुम् अर्हति, लैक् स्वरा. सो ञमगणानां विषये नासिकायाः प्रयोगः सर्वदा भवति, किन्तु स्वरेषु तादृशं नास्ति, यवलेषु अपि तादृशं न भवति. तत्र अनुनासिकसहितवर्णः अपि अस्ति, अनुनासिकविहाय अपि अस्ति. उदाहरणं य ञ व व ल ण इति. एतत् वयं भगवद्गीतायां वयं बहुवारं श्रुतवन्तः खलु. संयमः, संयोगः, संवत्सरः, संलाभः इति एतादृशप्रयोगः एतेन एव आगच्छति. एतेषां त्रयाणाम् अनुनासिकत्वम् अपि अस्ति. सो अत्र चन्द्रबिन्दुरूपेण एव तस्य स्पष्टीकरणं भवति. यत्र चन्द्रबिन्दुः अस्ति तस्य अनुनासिकयकारः इति अर्थः. अनुनासिकवकारः, अनुनासिकलकारः, अनुनासिकं विहाय केवलस्य लकारस्य वकारस्य एकारस्य अपि प्रयोगः भवति एव. स्पष्टं वा? अत्र परन्तु अत्र य इति यदि वदामः चेत्, इदानीं य इति अहं वदामि चेत् इ प्लस् अ इति वर्णद्वयम् अस्ति. अवगतं खलु? यदि अहं य इति वदामि तत्र यकारस्य तदनन्तरम् अकारस्य इति द्वयोः अपि मेलनेन एव य इति भवति. किन्तु यकारस्य एव अनुनासिकत्वं भवति, न तु अकारस्य. अकारस्य अपि भवति, स्वराः सर्वेषु अपि अनुनासिकत्वं भवति. अत्र स्पेशल् इत्युक्ते यकारस्य अनुनासिकत्वम् अपि भवति, तद्विना अपि भवति. कदा भवति कदा न भवति इति अग्रे वयं जानीमः. सो इदानीं वयम् अनुनासिकवर्णं दृष्टवन्तः. इदानीम् अनुस्वारः इत्युक्ते कः? यदि वयं सिंहः इति हंसः इति वदामः चेत् अत्र पश्यन्तु, अत्र उपरि we see a बिन्दु, केवलं बिन्दु. एतदेव अनुस्वारः. There is a difference between anunasika and anuswara. Anunasika is represented by Chandra Bindu and Anuswara is with a Bindu itself. That's all. So atra Anuswaraha ityukte only nose. Ham saha ham atra mukha ma yati vayam ma iti vadamaha. Ma ityukte atra oshtasya nasika dvayoho api upayogah bhavati. इति वदामः चेत् ओष्ठस्य उपयोगं न भवति, केवलं नासिकायाः एव उपयोगः अस्ति. तदेव भिन्नः, सूक्ष्मः भेदः. दट् इस् द डिफरेन्स् बिट्वीन् अनुनासिका, अनुस्वार एण्ड् मकार. इदानीम् अवगतं वा? तदेव वयं वदतु महोदय. एक बार पुनः वदतु. म इति पवर्गस्य पञ्चमवर्णः खलु. तत्र यदि वयम् उच्चारणं कुर्मः म इति वदामः चेत् ओष्ठस्य उपयोगं तादृशं नासिकायाः उपयोगम् अस्ति. किन्तु अनुस्वारः केवलं डाट् इति वदामः चेत् अत्र ओष्ठस्य उपयोगं न भवति, केवलं नासिकायाः उपयोगम् एव. दट् इस् द डिफरेन्स् बिट्वीन् द अनुस्वार अण्ड् अनुनासिक मकार. दो दे आर् काल्ड् अस् we see like ramam, we know like where to use we have this rule, right? यदि स्वराः सन्ति चेत् मकारस्य अनुस्वारः भवति. स्मरन्ति वा? रामं पश्यतु, रामम् आह्वय इति एव भवति खलु.
The same makara is getting converted to anuswara in this case, and it remains as a makara here. That is also a sandhi rule which we will see later. But dvayoho madhye sukshmaha bedaha asti. Atra anuswaraha, atra makaraha. एतत् अस्ति एतस्य मकारस्य उच्चारणसमये ओष्ठस्य तदा नासिकायाः उपयोगमस्ति अनुस्वारस्य उच्चारणसमये केवलं नासिकायाः एव प्रयोगः भवति तदेव सूक्ष्मः भेदः then this anunasika this makara is anunasika avagatam va that is what we saw in the atra pashyantu nyama ngana nanam nasika cha ityukte kandaha plus nasika cha also cha that is why we use the cha iti karanat kandaha api asti nasika api asti ma ityasya sthane ओष्ठः अपि अस्ति तादृशं नासिका अपि अस्ति इति वक्तुमेव अत्र च इति अस्ति किन्तु अत्र नासिका अनुस्वारस्य केवलं नासिका एव अनुस्वारस्य उच्चार उत्पत्तिस्थानमस्ति नासिका इदानीं स्पष्टं वा सो दीस् आर् द कामन् थिङ्ग् विच् वी कन्फ्यूस् वेरि फ्रीक्वेण्ट्लि सो अनुनासिका इत्युक्ते केवलं मुख नासिकया सहित उच्चार्यमाण शब्दः अनुनासिकः इति वदामः वर्गपञ्चमाः सर्वे अपि अनुनासिकाः नित्य अनुनासिकाः इत्युक्ते नासिका विना तेषाम् उच्चारणं न भवति यवळ सर्वे स्वराः तदनन्तरं यवळ तेषां द्विविधाः भवति अनुनासिकः अननुनासिकः इति स्पष्टं वा किमपि प्रश्नाः सन्ति चेत् पृच्छन्तु वयम् अग्रे अनुनासिकविषये गच्छामः महोदय रामं पश्यतु रामम् आह्वयतु भेदं किम् अस्ति अत्र अनुस्वारः एतदेव लेखननियमम् इति वदामः वयं लेखनसमये यदि अग्रे that I know like is there any difference in the sound we pronounce or both are same निश्चयेन भवति अत्र अनुस्वारस्य रामं रामम् इति वदामः चेत् अन्तिमः इम् अस्ति खलु तत्र ओष्ठस्य प्रयोगः नास्ति अनुस्वारस्य केवलं नासिकायाः एव नासिकाद्वारा एव प्रयोगः किन्तु म इति वदामः चेत् ओष्ठस्य नासिकायाः द्वयोः अपि उच्चारणम् आवश्यकं तदेव भेदः एतदस्ति अनुनासिकवर्णः किन्तु अत्र नासिका मात्रमेव नासिका मात्रम् अत्र ओष्ठं प्लस् नासिका द्वयोः अपि this is not related to anunasika this is just because it's a common confusion between ma and that's why I wanted to say here if you are clear about this nitya anunasika and other yavada and swara then it's fine अस्तु इदानीम् अनुनासिकसन्धिः इत्युक्ते यत्र अनुनासिकः अनुनासिकवर्णः आदेशः भवति तत्र अनुनासिकसन्धिः इति वदामः पदान्ते वर्गीयव्यञ्जनम् इत्युक्ते क ख ग ग ङ च च ज ज ञ एते सर्वे सन्ति पदान्ते पूर्ववर्णस्य स्थाने परवर्णस्य स्थाने अनुनासिकवर्णः इत्युक्ते ञम् ञम ङ ण न इत्येतेषु एकः अस्ति चेत् क्रमशः वर्गपञ्चमस्य आदेशः भवति that is why we saw the jashtva sandhi विषये वयं why we are so we were seeing only about the padanta vargiya vyanjana not the we are not including the panchama varna here there is a reason for that we'll see we are going step by step first we saw the jashtva then shtutva then anunasika so if we go the order if we go we'll understand most of these niyama overlap in jashtva sandhi also it is vargiya vyanjanam here also it is vargiya vyanjanam kintu atra jashtva sandhi विषये पश्यामः चेत् मृदुव्यञ्जनम् अथवा स्वरः अत्र ञम् वर्गपञ्चमाः सन्ति चेत् क्रमशः वर्गपञ्चमस्य आदेशः भवति स्पष्टं वा अस्तु इदानीं वयं There was this third thing which you were saying like that I didn't get. which one mहोदय You go a little bit up like this one, this Hansaha, like you were saying something that was not very the same one like Ramam Hamsaha atra makarah asti va anuswarah asti va Makara at the end.
I'm not asking about the end. Hamsaha ityatra. Hamsa that is Vada Nasal. Anuswaraha. Only Anuswaraha. no. If you see a dot or bindu, it is anuswara. If you see a chandra bindu, it is anunasika. Atra ma asti. Ma is a anunasika varana, whereas im is a kevalasya nasikayaha prayojanam eva atra asti. Anuswarasya. Ham saha iti. Okay. रामं हंसः वणम् इति यत्र वदामः तत्र अनुस्वारस्य उच्चारणं केवलं नासिकायाः द्वारा एव भवति. ओष्ठस्य प्रयोजनं न भवति इति एव विषयम्. स्क्रीन् दृश्यते खलु? अखिल महोदय वदतु. नमस्ते. नमस्ते. पुनरेकवारं अनुनासिकसन्धिः नियमः वक्तुं शक्यते? वदामि. सो पूर्ववर्णस्य स्थाने वर्गीयव्यञ्जनानि इत्युक्ते वर्गपञ्चमं विहाय सर्वेषां ग्रहणं भवति. क च ठ त प सर्वेषां वर्गाणां वर्गपञ्चमं विहाय अन्ये वर्णाः सन्ति चेत् ते एव वर्गीयव्यञ्जनानि इति वदामः. पदान्ते वर्गीयव्यञ्जनं तदनन्तरं ञम् इत्युक्ते ञम् इत्युक्ते ञम ङ ण नम् इत्युक्ते वर्गपञ्चमाः. परवर्णः वर्गपञ्चमाः, पूर्ववर्णः वर्गीयव्यञ्जनमस्ति चेत् क्रमशः वर्गीयव्यञ्जनानां स्थाने तत्तत् वर्गस्य पञ्चमवर्णस्य आदेशः भवति. What is this paravarnah? No? Nyam, what is that? ञम् इत्युक्ते वयं प्रत्याहारे दृष्टवन्तः खलु. माहेश्वरसूत्रेषु ञम् इत्युक्ते ञ म ङ न नम्, ञ म ङ न इम् इति वर्गपञ्चमानां ग्रहणं ञम् इति प्रत्याहारेण भवति. सो अत्र वयम् अच् इति जानीमः खलु. अच् इत्युक्ते सर्वे स्वराः, हल् इत्युक्ते सर्वे व्यञ्जनानि, ञम् इत्युक्ते सर्वाणि वर्गपञ्चमानि. So rather than saying the panchama varga panchamaha, I have put it as nyam. Otherwise you can take it as nyama ngananam अथवा अनुनासिक वर्णः. अनुनासिक. अनुनासिक. या ञम् सर्वे अपि अनुनासिकाः खलु. ञम् इत्युक्ते के के? आम् आम्. ञम् अत्र पश्यतु. ञम ङ न न. ञ ञ म ञम ङ न. सो वर्गपञ्चमानां ग्रहणं ञम्. अनुनासिकवर्णानाम् इति अपि वक्तुं शक्यते, वर्गपञ्चमानां ग्रहणम् इति अपि वक्तुं शक्यते. तेषां ग्रहणं ञम् इति प्रत्याहारेण भवति. ञम् इत्युक्ते इट्स् अ शार्ट् फार्म् फार् अनुनासिकास्, अथवा यू कैन से अनुनासिका आल्सो. So when it is followed by anunasika, then the vargīya vyanjana get adesha to the corresponding varga panchamas. Vak plus moolam. Vak वाक् मूलम् इत्युक्ते किं भवति? वाङ्मूलं. कथं भवति? कवर्गस्य पञ्चमवर्णः क्रमशः न अस्ति. सो अत्र एव अस्माभिः चिन्तनीयं, किञ्चित् अवधानम् आवश्यकं. क इति वर्गीयव्यञ्जनं, म इति अनुनासिकवर्णम् इति वयं जानीमः. म तद् मृदुव्यञ्जनमपि. प्रथमं जष्ट्वं भवति. जष्ट्वं भूत्वा एव अग्रे भवति. वाग् प्लस् मूलं, तदनन्तरं गकारस्य स्थाने वर्गपञ्चमस्य आदेशः भवति. वाङ्मूलम् इति भवति. प्रथमं जष्ट्वं भूत्वा तदनन्तरम् एव अनुनासिकः भवति. किमर्थं? जष्ट्वं क्रमशः पश्यामः चेत् जष्ट्वं पूर्वमेव आगच्छति. तस्य so these are the sandhis which have overlaps: jashtva, shtutva and even anunasika. But the order should be followed. When there is overlap between all the three sandhis, we have examples later. Sometimes it will appear as if anunasika is there, but before that you will have jashtva as well as shtutva. You have to come in that order only. First jashtva,
then shtutva, then only anunasika. If the niyama is met, atra shtutvasya आवश्यकं नास्ति. केवलस्य जश्त्वस्य नियमः एव अस्ति इति कारणात् अत्र जश्त्वं कृतं. कुत्रचित् ष्टुत्वस्यापि नियमः भवति. तस्मिन् समये जश्त्वं कृतं जश्त्वात् अनन्तरं ष्टुत्वं तदनन्तरम् अनुनासिकः इति भवति. किमर्थम् इत्युक्ते जश्त्वं प्रथमं भवति. सूत्रक्रमेण जश्त्वं तदनन्तरं ष्टुत्वं तदनन्तरमेव अनुनासिकः कर्तुं शक्यते. दिस् इस् काल्ड् अ शास्त्रीयक्रम. यु हेव् टु ग्रो इन् दट् आर्डर्. अस्तु, इदानीं वयं किञ्चित् अभ्यासं कुर्मः. मधुमती महोदय, भवती आरम्भं करोतु. वाग् नियमः. So it is वाक् नियमः, but वाग् नियमः becomes वाङ् नियमः. पूर्ववर्णः कः, परवर्णः कः, आदेशः कः? पूर्ववर्णः गकारः, which is वर्गीयव्यञ्जनम्. परवर्णः ञम् वर्णः, अनुनासिकः नकारः. अनुनासिकः नकारः. गकारवर्णस्य पञ्चम वर्णः ङ भवति. उत्तमम्. अतः वाङ् नियमः, वाग् नियमः, वाङ् नियमः भवति. उत्तमम्. अत्र वाङ् नियमः इति भवति. पूर्वमेव जष्ट्वं कृतम् आसीत्. अत्र वाक् प्लस् नियमः न इति ऋतुव्यञ्जनम् इति कारणात् वाक् इति अभवत्. तदनन्तरं इदानीम् अनुनासिकः भवति. अत्र सर्वत्र अनुनासिकसन्धिः विकल्पमेव पदान्ते भवति इति कारणात् विकल्पेन एव भवति. अतः वाङ् नियमः इत्यपि वक्तुं शक्यते, वाक् नियमः इत्यपि वक्तुं शक्यते. एकस्मिन् स्थाने एव नित्यं भवति. यदि अनुनासिकप्रत्ययः मयम् अथवा मात्रं, परवर्णस्य स्थाने मयं मात्रम् इति प्रत्ययाः भवन्ति चेत् एव नित्यं भवति. अन्यत्र सर्वत्र एतत् विकल्पेन एव भवति. तदपि एकं विषयं मनसि स्थापनीयम्. सो एषः सन्धिः विकल्पेन एव भवति. पदान्ते अस्ति, अतः विकल्पेन एव भवति. वाग्मूलम् इति अपि द्वयोः अपि वक्तुं शक्यते. किन्तु परवर्णस्य स्थाने प्रत्ययः अस्ति चेत्, मयम् अथवा मात्रम् इति प्रत्ययः अस्ति चेत् तत्र नित्यं भवति, तत्र विकल्पेन नास्ति. सो सर्वत्र वाङ् नियमः, वाग् नियमः इति द्वेधा वक्तुं शक्यते. अग्रिममपि वदतु मधुमती. तद् प्लस् मङ्गलं. सो तत् मङ्गलम् अभवत्. सो जष्ट्वसन्धिः अभवत्, अतः तद् मङ्गलं भवति. पूर्ववर्णस्य पदान्ते दकारः अस्ति. परवर्णस्य आदौ मकारः अनुनासिका अस्ति. तद् मङ्गलं. दकारस्य स्थाने पञ्चमवर्गः मकारः आदेशः न भवति. आदेशः लकारस्य स्थाने नकारः. किं भवति? सो तन् मङ्गलम् अभवत्. तन्मङ्गलम् अथवा तद् मङ्गलम् इति वक्तुं शक्यते. पूर्ववर्णः वर्गीयव्यञ्जनं, परवर्णस्य आदौ म इति अनुनासिकवर्णः, अतः वर्गीयव्यञ्जनं दकारस्य स्थाने वर्गपञ्चमः नकारस्य आदेशः भवति, तन्मङ्गलम् इति. अस्तु. Can I do the next one? Because I have to go then. I'll only listen. करोतु महोदय. Tasmat madhyam. It would be then jashtva sandhi. It would tasmat
madhyam. Tasmad then madhyam. Tasmat madhyam, and then it could be like no tasman. Would it be then tasman madhyam? Tasman madhyam अथवा तस्मात् मध्यम इति द्वयमपि भवति. अग्रिमं Chit mayam. It could be jashp also. The chit mayam. चिद्मयम्. And then it could be then this chin mayam. अत्र विकल्पेन भवति वा नित्यं भवति वा? विकल्पेन मयम् इति मयम् अथवा मात्र इति द्वे अपि प्रत्ययाः सन्ति चेत् नित्यं भवति. चिन्मयम् इति सर्वदा चिन्मयम् इति एव भवति. चिद्मयम् इति न भवति. अत्र नित्यं भवति सन्धिः. अनुनासिकसन्धिः कदा नित्यं भवति? यत्र परवर्णस्य स्थाने परवर्णः मयम् अथवा मात्रा इति प्रत्यय अनुनासिकः भवति तदा नित्यं भवति. अन्यथा नित्यं न भवति. विकल्पेन भवति. So maya and matra, they are pratyayas. When the paravarna starts with pratyayas, the sandhi is not optional, it is nitya. Could you explain why it is nityam again? Mayam atra madhyam iti pashyamah chet अत्र मयम् इति अस्ति खलु. वयं कोशे एकनिमिषम्. Okay. Yes, now it's clear. I remember. Mayam iti, that is a tadida affix. Mayat iti pratyaya. एतत् प्रत्ययः अस्ति. प्रत्ययः अस्ति चेत् नित्यं भवति, अन्यथा विकल्पेन भवति. There are two common pratyayas, mayam and matram. So if you see in kosha, maya is a tadida pratyaya. Mayat iti pratyaya, tatra takarasya lopah bhavati, maya iti bhavati. Etat pratyayah asti, padam nasti. If it is a pratyaya, then we always know. If it is a prakriti pratyaya bhava, then it is nityam. If it is padante, then it is optional. Pratyaya means what? It is added to something to make a word. Vikarana pratyaya, krut pratyaya, or something, some tadida pratyaya. Sarve api pratyayaha padasya dhatoho samipe yojanam kurumah chet padasya nirmanam bhavati. So it is in the process of the word formation of the word. So mayam matra iti, they are popular. They both are pratyayas. So in case of pratyaya, the paravarna is a pratyaya, starts with a pratyaya adav anunasika, then the sandhi is nityam and not optional. So chinmayam iti nityam bhavati. Mahoday, so should we do the jastvam? Nischayena. So even when you do or not, the final answer will be anyway same. Even if it is the also the na. There is no difference in the final answer, but actually the krama is first jashtvam, then only anunasikah bhavati. Agrimam api karotu Mahoday. Mahoday, we have to write jashtvam also? Yes. Here? Yes. Achha. Make it a two-step process. Chid plus mayam jashtvam, then anantaram chinmayam nityam. Iti tadrasham. Vayam etadrasham apekshitam va iti na janami. Kintu etat uttamam. Asmakam jnanartham uttamam bhavati. Prashant Mahoday agrimam api karotu. Anaram bhat naish kamar Naishkarmyam. So again it's third. Then it would be like anaram bhat naish karmayam. And then it would be an anarambhan naish karmyam. karmyam. Anaramban naishkarmyam iti bhavati.
अत्र अनारम्भात् नैष्कर्म्यम् इति अपि भवति, अनारम्भान् नैष्कर्म्यम् इति अपि भवति। अत्र विकल्पेन भवति। इदानीं काञ्चन महोदय। महोदय मृद्मयम् it will be मृण्मयम्। अत्र विकल्पं वा? नित्यं। मयम् इति प्रत्यय अनुनासिकः, अतः अत्र नित्यं भवति। अग्रिमं तस्मात् मनुष्येषु it will be तस्मात् मनुष्येषु आदौ जस्वं भवति, तकारस्य दकारः भवति, अनन्तरं दकारस्य नकारः भवति। तस्मान् मनुष्येषु इति भवति। तस्मान् मनुष्येषु, तस्मात् मनुष्येषु इति द्वे अपि भवति। अग्रिमं लक्ष्मी महोदय। कश्चित् मम, कश्चन मम भवति। कश्चित् मां, कश्चित् मां, कश्चन मां, या कश्चित् मां, कश्चिन् माम् इति भवति। नियममपि वदतु। वर्गीय व्यञ्जनं दकार पूर्ववर्ण, परवर्ण अनुनासिक, अधिकम अनुनासिक, विश्वराड् नमति. So this d will become ana. So विश्वराड् नमति, वर्गीय व्यञ्जन डकार, अधिकम अनुनासिक नकार। उत्तमं। सो पूर्ववर्णः वर्गीयव्यञ्जनं, परवर्णः अनुनासिकः, अतः वर्गपञ्चमस्य डकारस्य स्थाने नकारः आदेशः भवति। उत्तमम्। अत्रापि विकल्पेन भवति। अग्रिमं रीता महोदय। महोदय स्यात् निश्चितं। प्रथमः जष्ट्वं स्याद् निश्चितं, अनन्तरं स्यान्निश्चितं विकल्पेन। उत्तमं। पूर्ववर्णः दकारः, परवर्णः अनुनासिकनकारः, अतः वर्गपञ्चमः नकारस्य आदेशः भवति। अग्रिमं तत् निराकरणं। तत् अत्रापि प्रथमः जष्ट्वं भवति, तद् निराकरणम्। अनन्तरं वर्गीयव्यञ्जनस्य पञ्चमं वर्णस्य आदेशः भवति, तन्निराकरणम्। उत्तमम्। अग्रे मधुमति महोदय। जगत् माता, जगन्माता। उत्तमं। जगद् इति जष्ट्वान्, जगन् इति अनुनासिक। सन्मार्गः, सन्मार्गः। उत्तमं। नियमम् एकवारं वदतु। जष्ट्वस्य नियमं, तदनन्तरम् अनुनासिक। जष्ट्वसन्धेः नियमः कः? पूर्वपदान्ते पूर्ववर्णः वर्गीयव्यञ्जनं, पूर्ववर्गः वर्गीयव्यञ्जनं, परवर्णः स्वरः मृदुव्यञ्जनं वा अस्ति चेत् पूर्ववर्णस्य स्थाने क्रमशः जष्ट्व वर्गतृतीयस्य आदेशः। वर्गीयव्यञ्जनात् अनन्तरं स्वराः मृदुव्यञ्जनानि सन्ति चेत् वर्गीयव्यञ्जनस्य स्थाने क्रमशः तद्वर्गस्य वर्गतृतीयस्य आदेशः भवति। अनुनासिकसन्धेः नियमं वदतु।
पूर्ववर्णस्य पदान्ते वर्गीयव्यञ्जनानि अस्ति चेत् परवर्णस्य आदौ अनुनासिका भवति चेत् तत् पूर्ववर्णस्य विद्यमानवर्गीयव्यञ्जनानि पञ्चम वर्णस्य आदेशः भवति। वर्णस्य क्रमशः आदेशः। उत्तमम्। इदानीं वर्षा महोदय अस्ति वा? तन्मे विभज्य सन्धिं कृत्वा विभज्य वदतु। आम् महोदय, वदतु। का वदामि? तन्मे इति अस्ति, तत्र सन्धिं विभज्य तत् पदानि कानि इति वदतु। ओके, तन्मे, सो इस् तत् मे अथवा तद् मे। के सन्धयः? सन्धयः जस्त्वसन्धः and then अनुनासिकसन्धयः। तत् प्लस् मे, तकारस्य स्थाने दकारः भवति, दकारात् अनन्तरं म इति अस्ति इति कारणात् दकारस्य स्थाने नकारः, वर्गपञ्चमस्य आदेशः भवति। उत्तमम्। अग्रिमं? धन्यवादः। अहं न दृश्यते, अहं न जानामि। न दृश्यते वा? नो, स्क्रीन् न दृश्यते। इदानीं दृश्यते वा? आम्, दृश्यते। यन्मण्डलं, सो इट्स् यन्मङ्गलं, सोरि, यत् इट्स् यत् मङ्गलं। प्रथमं जस्त्वसन्धिः भवति, देन् यत् बिकम् यद्, सो तत् वर्गस्य तृतीयः अक्षर तकारस्य तकारवर्गस्य तृतीय अक्षर द अस्ति चेत् सो तद् मङ्गलम्, and then अनुनासिक सन्धि भवति, सो यन्मङ्गलम्। यन्मङ्गलम्, यत् प्लस् मङ्गलं, तदनन्तरं यद् प्लस् मङ्गलं, तदनन्तरं यन् प्लस् मङ्गलम् इति क्रमशः भवति। धन्यवादः। किं महोदय, अहं वदामि? दृश्यते खलु स्क्रीन्? आम्, दृश्यते। यन्मनः, it will be आदौ यत् मनः, जश्वसन्धि भूत्वा यद् मनः। जश्वसन्धि नियमः, तकारस्य दकारः भवति, दकारस्य अनुनासिकः वर्णः नकारः भवति। पूर्वपदं वर्गीयव्यञ्जनं, परपदं अनुनासिक वर्णः अस्ति चेत् अनुनासिकसन्धिः भवति। यत् प्लस् मनः इति तकारात् अनन्तरं मृदुव्यञ्जनम् अस्ति इति कारणात् तकारस्य दकारः भवति जष्ट्वं भूत्वा, तदनन्तरं दकारात् अनन्तरम् अनुनासिकमकारः इति कारणात् दकारस्य नकारः अनुनासिकसन्धिः भूत्वा। अग्रे वाङ्मे, तत्र भवति आदौ वाक् मे भवति, तस्य जस्त्वं भूत्वा कवर्गस्य तृतीय वर्णः ग भवति। अनन्तरं परे पूर्ववर्णः वर्गीयव्यञ्जनं, परवर्णः मृदुव्यञ्जनम् अस्ति चेत् जस्त्वं भवति। अनन्तरं गकारस्य परवर्णः वर्गीयव्यञ्जनं, पूर्ववर्णः वर्गीयव्यञ्जनं, क्षम्यतां, पूर्ववर्णः वर्गीयव्यञ्जनं, परवर्णः अनुनासिक वर्ण अस्ति चेत्
मे वाङ्मि वर्गपञ्चमस्य आदेशः भवति गकारस्य ककारस्य गकारः गकारस्य ङकारः इति वर्गपञ्चमस्य आदेशः भवति क्रमशः उत्तमं लक्ष्मी महोदय तन्नाशः तद्नाशः जस्व अस्ति तदनन्तरं तत् नाशः भवति प्रथमं तत् नाशः तदनन्तरं तद् नाशः तदनन्तरं तन्नाशः इति भवति क्रमशः एकवारं नियमं वदतु जष्ट्वसन्देहनियमः पूर्ववर्णः वर्गीयव्यञ्जनाय अनुनासिकविहाय परवर्णः अश् मृदु स्वरा अथवा मृदुव्यञ्जनानि आदेशः वर्गीय तृतीय वर्णः आदेशः भवति अनुनासिक नियमः वर्गीय परवर्णे वर्गीयव्यञ्जनानां पूर्ववर्णः अनुनासिकविहाय वर्गीयव्यञ्जनानि परवर्णः अनुनासिक अथवा ञम् द्वे अपि समानमेव अनुनासिकस्य प्रत्याहारः एव ञम् आदेशः अनुनासिकवर्णः आदेशः भवति उत्तमं so anunasika is comes and it's a subcategory it comes within this niyama of jashtva in the place of swaraha mridu vyanjana if you see the anunasika then you have that but the adesha is different so most of the places jashtva happens and then the anunasika happens it is mostly it is like that only also we have this ta varga and ta varga to confuse us more so today just we know very well that all the sandhis are going to be anunasika so it was very easy we definitely know the next sandhi will be anunasika so with closing our eyes we'll say jashtva anunasika but when we come across a word there can be three possibility the purva varna is a vargiya vyanjanam the para varna can be a mridu vyanjanam as well as a anunasika varna if you see takara or takara, it is a vargiya vyanjanam as well as a ta vargaha or ta vargaha. In that case, the possibility for shtutva and shtutva is also there. So this is an overlap between all the three sandhis. So we have to be very keep revising all the three sandhis again and the niyamas for all the sandhis. So if you see a varna, try to find out is a vargiya vyanjana or a ta varga or ta varga or a mridu vyanjana or anunasika varna. So we have to pay attention to each and every category, then only we can rule out the niyamas and come to the proper sandhi. Astu, agrimam karoti. मन्यसे एतद् मन्यसे जष्ट्वसन्धेः एतत् मन्यसे एतत् मन्यसे तदनन्तरम् एतद् मन्यसे तदनन्तरम् एतन् मन्यसे प्रथमं जष्ट्वं तदनन्तरम् अनुनासिकं हरिता महोदय प्राङ्गो प्राङ् मोक्षात् oh I was not able to read it प्राङ् मोक्षात् प्राक् मोक्षात् जष्ट्वं भूत्वा प्राग् मोक्षात् अनन्तरम् अनुनासिकसन्धिः प्राङ् मोक्षात् इति भवति प्राक् मोक्षात् तदनन्तरं प्राग् इति जष्ट्वं भूत्वा तदनन्तरं प्राङ् इति अनुनासिकसन्धि भूत्वा अग्रिमं तस्मान् सकारः आगच्छति अत्र सकारः कुत्र तस्मान् तस्मात् तस्मात्
तस्मात् अधिकं न जष्ट्वं भूत्वा तस्माद् अधिकं न अनुनासिकसन्धिः पश्चात् तस्मान्न उत्तमम् अत्र तकारात् अनन्तरं नकारः अस्ति खलु अत्र श्रुत्वम् अथवा चुत्वं भवति वा I was thinking about that महोदय What is the श्रुत्वास् नियमः कः शुत्वं सकारस्य शकार च वर्गाभ्यां योगे सकारस्य स्थाने शकारः भवति देन् श्रुत्वस्य नियमम् एकवारं वदतु अत्र दृष्ट्वा एकमेव नियमः स्मरामि सकारस्य शकार च वर्गाभ्यां योगे सकारस्य स्थाने शकारः भवति त वर्गस्य च वर्गेण योगे तकारस्य स्थाने क्रमात् च वर्गस्य आदेशः भवति उत्तमं तदेव स तु फॉलोड बाय श चु स तु स्थाने श चु भवति तो अत्र पश्यतु अत्र पूर्ववर्णः द इति स्वीकरोतु त अथवा द परवर्णः न द्वे अपि त वर्गः एव त द त न so this confusion comes very frequently ta ta da ta na so ta tha dha na so na and ta athava the they all are ta vargas only so ta varga is followed by ta varga only so no shtutvam or shtutvam no shtutvam so we get easily carried over because of this na ma when na comes when the same varga category come close to each other nothing happens so atra shtutvam na bhavati idanim shtutvasya niyamam vadatu अत्र दृष्ट्वा अपि वदतु चिन्ता नास्ति सकारस्य मूर्धन्यशकार अथवा ट वर्गाभ्यां योगे सकारस्य स्थाने मूर्धन्यशकारः भवति तत्पश्चात् त वर्गस्य ट वर्गेण योगे त वर्गस्य क्रमशः ट वर्गः आदेशः भवति ट वर्गस्य आदेशः स तु when followed by sh and tu the sa tu will get converted to sh and tu so in both the cases sa tu is there sa and ta varga sa ta ta da ta na is there when it is followed by sh and cha the sh and cha get the upper hand which is called as chutva sandhi when the sa and ta is followed by sh and ta get the upper hand and they get converted to the corresponding vargiya letters so this is called as shtutva so both the cases sa tu is there in shtutva cha vargah is there whereas atraiva pashyantu ish chu in both the cases sa tu is there if it is followed by ish chu then ish chu gets the predominance if it is followed by ish and tu ish tu gets the predominance that is just shtutva and shtutva it can be either on both paravarana or purvavarna that is a special niyama for shtutva and shtutva so atra pashyamah chet atra ta as well as na they both belong to the same ta varga and so there is no shutvasya niyamah nasti kevalam jashtvam tadanantaram anunasika so only ta gets ta vargasya replacement comes ta varga when followed by cha varga or ta varga gets replaced when the same ta varga is followed nothing happens they coexist happily ta and cha and ta they cannot coexist cha and ta they have the upper hand and they have the adesha over ta varga धन्यवादः jagan mitya kasyaha avasarah every time it gets revised every time I think now I got to know what is shutvam and shutvam
every it will happen the revision. same again and again. Even after 1 year, it appears new to me. Sometimes sometimes it will be like totally will be lost and it will come to zero. Nothing. It happens Now, again and again. We have to keep revising again and again. Mahoday, this time when you mentioned, when you explained, now it becomes really very clear to me. Sa and ta are the same. Here, either sha or cha varga or murdhanya shakara or ta varga. They So get the the name upper hand. itself, most of the sandhis, the adesha gets a name. So jash becomes adesha, so it is called as jashtva. Ish and chu becomes adesha, so stu iti bhavati. Ishtu becomes adesha, so ishtu. Anunasika becomes adesha, so it is anunasika sandhi. So that is an easy way to remember. Now it's very clear, Mahoday. Dhanyavada. Bahava dhanyavada. When you just mentioned it, no? So this is a new way of thinking it. So I एतत् got it very वर्णोत्पत्ति clear. स्थानानां ज्ञानम् अस्ति चेदेव अवगन्तुं शक्यते, because we know that, but the reason is sa and tu they are very submissive, whereas this sha and chu and sha and tu they are overpowering, so they overpower sa and tu when they come across sa and tu. That is a sandhi here. अस्तु, मधुमती महोदय अग्रिमं करोतु. जगन् मिथ्या जगद् मिथ्या जगत् मिथ्या. उत्तमम्. जगत् मिथ्या जगद् मिथ्या इति भवति. अग्रिमम् अहन् नक्षत्रम् अहद् नक्षत्रम् अहत् नक्षत्रम्. उत्तमम्. महत् देन् महद् देन् महन् इति भवति. उत्तमम्. अग्रिमं काञ्चन महोदय. आं महोदय. षण्मासः तत्र आदौ षट् मासः, अनन्तरं षड् मासः, अनन्तरं षण्मासः. षण्मासः. So we usually forget this at so in jashtva sandhi there is one more lower portion called sh. Padante ish asti chet tasya dakarah bhavati. So this is not a vargiya vyanjanam, this is a sha gets converted to da, and this da gets converted to the corresponding da na murdanya nakara. Agreement? It is mat nama, man nama. So adau mat nama, anantaram mad namah, anantaram man namah. Mat nama, mad nama, then man nama. Lakshmi Mahoday. तन्मात्रं तद्मात्रं तत्मात्रम्. अत्र मात्रम् इति प्रत्ययः अस्ति, तत्कारणात् अत्र नित्यं भवति. तद् मात्रम् इति वक्तुं न शक्यते. तद् मात्रं तन्मात्रम् इति एव भवति. अत्र नित्यं. यत्र यत्र मयम् अथवा मयं मात्रा एते एव प्रसिद्धाः प्रत्ययाः. अन्ये के सन्ति इति अहं न जानामि. एते एव प्रधानरीत्या एतदेव दृश्यते. एते अस्ति चेत् नित्यं भवति अत्र. उन्मादः उद्मादः उत्तमादः. उत्तमम्. उत्मादः उद्मादः देन् उन्मादः. इट् बिकेम्स् उन्मादः. उत्तमम्. अस्तु, इदानीं विषयम् अस्ति. So far हल् सन्धिषु स्वरसन्धिविषये अथवा विसर्गसन्धिविषये क्रमः नास्ति. So there is generally no overlap of the niyamas and there is no krama in swara sandhi as well as in visarga sandhi. Whereas in hal sandhi there is overlap of niyamas. Just like just before we saw jashtva sandhi, anunasika sandhi, they both have almost same niyama, except that in the second one the paravarna is a anunasika, whereas here it is a broad mruduvarna. So tadarsham shtutva sandhi, shtutva sandhi iti, there is a overlap of niyamas in many sandhis. The right side I have given the sutra sankhya. If you see in Ashtadhyayi, the Ashtadhyayi
Adhyayah 8, second pada, 39th shloka deals with Jashtva. The 40th shloka of the 4th pada of 8th Adhyaya deals with Shtutva, and the 41st Shtutva, and the 45th with Anunasika. So this is the Krama. So if there is any overlap of Niyama, you have to follow this order. So if the Niyamas of all the four sandhis are met, then we have to go in the order. First Jashtva, then Shtutva, then Anunasika. Tadrishameva Gattavyam. Straight away you cannot go to Anunasika. That is called as Shastriya Krama. So there is one example now. We will see that. Shad plus Namani. Idanim Madhumati Magade. Atra vadatu. Purvavarnaha kaha, paravarnaha kaha iti pratamam vadatu. पूर्ववर्णः टकारः परवर्णः वर्गीय व्यञ्जन Takarah is a Vargiya Vyanjanam. Ta Vargaha api. Ta Vargaha. So Ta Varga means Vargiya Vyanjanam ityukte. It can either come in Jashtva as well as in Anunasika. If I say Vargiya Vyanjanam as a Purvavarna, it is a Niyama. If the Purvavarna is a Vargiya Vyanjana, it can be either Jashtva or Anunasika. So two possibilities are there. And Ta is also a Ta Vargiya Varna. In such case, Shtutvasya possibility is also there. So just by looking at the first letter, we come to know that there is possibility of Jashtva, Shtutva, and as well as Anunasika. Idanim Paravarnaha kaha. Paravarnaha Anunasika. Paravarnaha na ityukte Anunasika mridu vyanjanam ta vargasya panchama is also a ta vargasya panchama. So it comes Anunasika api. Tatra pashyamah chet na is a mridu vyanjanam. It is a Anunasika varna as well as a ta vargasya panchama varna. So mridu vyanjanam asti chet Jastvasya niyamah asti. Anunasika asti chet Anunasika sandehe niyamah asti. Ta vargaha asti chet Shtutvasya adava Shtutvasya dvayoho api sat iti dvayoho api niyamah asti eva. So we have all the four and all possibilities of all the four sandhi. But just because there is ta as a paravarna, which sandhi is ruled out? Sorry, come again. Sorry, I lost. The ta varga, ta is Vargiya Vyanjanam ta varga. So the paravarna ta iti karanat Jashtvam, Shtutvam, Anunasika. Trayoho sandhi. Trayanam Shtutva na bhavati. Shtutva is ruled out. Why? Because it is takara. It is cha varga. If it is a cha varga, then Shtutva. In which case Shtutvam will be not. Yeah, there is possibility of Jashtva, there is possibility of Shtutva, and there is possibility of Anunasika. In fact, all the three happens. If you can straight away go to Anunasika, if you see that ta followed by na, Vargiya Vyanjanam Anunasika, so Shan Namani, iti vayam likamah chet doshaha bhavati. So Shat Namani, Jashtva bhavati. So as per the order, which sandhi? So Shat plus Namani atra Jastvasya niyamam asti, Shtutvasya niyamam asti, Anunasikasya niyamam api asti. So Pratamaha kaha sandhi? Jashtva sandhihi karaniyaha. So Shad Namani. It becomes Shad. Jashtvam bhutva Shad Namani bhavati. Anantaram Shad plus Namani idanim Purvavarnaha kaha? Takaraha. Paravarnaha Anunasika. Nakaraha. Tavargasya Anunasika. Tavargaha api asti, Anunasikaha api asti Nakaraha. Ataha dvayoho Shtutva Anunasikayoho api niyamaha asti. Dvayoho. So Shad iti Vargiya Vyanjanam Dakaraha. Anunasika Paravarnasya adau ta Vargaha. इदानीम् अवगच्छन्ति वा अहं किं वक्ष्यामि इति ड इत्युक्ते इट् इस् टु वर्गः as well as वर्गीयव्यञ्जनं करेक्ट् न इत्युक्ते एतत् त वर्गः अनुनासिका सो द्वयोः त तु इति अस्ति चेत् ष्टुत्वं भवति वर्गीयव्यञ्जनम् अनुनासिकः अस्ति चेत् अनुनासिकसन्धिः भवति
Spashtam va? So we have Ama. two sandhis niyamas are met here. Shtutva sandhis niyama is also met, Anunasika sandhis niyama is also met. But what we should do first? Shtutva. Shtutvam. Shtut. Because it precedes Anunasika. Anunasika is 45 and Shtutva is 41. So we have to go for Shtutva first and not Anunasika. So idanim Shtutvam karotu. Kim bhavati? So Shat plus Actually, see, it is a apavada of Shtutva. Smaranti va? Shtuttvasya apavadaha kaha? one. नाम नवति नगरिन् वर्जयित्वा पदान्तस्य ट वर्गात् परं नाम नगरी नवति ष्टुत्वं न भवति अत्र पश्यतु नाम इति अस्ति ट वर्गात् अनन्तरं नाम नवति नगरिन् विहाय अन्ये ट वर्गाः सन्ति चेत् श्रुत्वं न भवति ट वर्गात् अनन्तरं नाम नवति नगरिन् विहाय अन्ये ट वर्गाः त न अस्ति चेत् श्रुत्वं न भवति किन्तु अत्र नाम अस्ति नाम इति what is this अपवादस्य अपवादः तत् कारणात् अत्र श्रुत्वं भवति अवगतं वा का वक्तुम् इच्छति प्रीता महोदय भवती वदति वा श्रुत्वस्य अपवादम् अत्र दृष्ट्वा वदतु पदार्थे ट वर्ग अथवा ट वर्ग भवति तत्पश्चात् नाम नवति नगरी विहाय शुत्वं न भवति so when t varga is followed by na you have to look for two things when two is followed by two you have to be very careful atra generally shtutvam na bhavati except nama navati nagarin when two varga is for anya the other possibilities happen atra pashyantu so shtutvasya sa tu sha tu these are the apavadas the arrow marks they give the detail about the apavada takarat anantaram sha vargah asti chet shrutvam na bhavati takarat anantaram sa vargah अथवा sa अथवा ta vargah asti chet api shrutvam na bhavati so na nama navati nagarin they come under the category of tu varga eva but still there is an exception to that exception so when ta varga followed by nama navati nagarin shtutvam bhavati so atra shtutvam bhavati so shtutvasya niyamam is there so it becomes after shtutvam bhutva kim bhavati kutra adeshah bhavati ta vargasya va ta vargasya va ट वर्गस्य आदेशः भवति ta is the weakest so ta and ta is the weakest so ta vargasya sthane आदेशः भवति so नकारस्य स्थाने नकारः मूर्धन्य नकारः आदेशः भवति एतावत् पर्यन्तं स्पष्टं वा क्लेशः अस्ति वा महोदय पुनः एकवारं वदामि वा महोदय कृपया अत्र जष्ट्वस्य विषये क्लेशः नास्ति इति मन्ये इदानीम् अत्र पश्यतु जष्ट्वं भूत्वा षड् प्लस् नामानि इति अस्ति अत्र डकारः अस्ति डकारः इत्युक्ते ट वर्गः वर्गीयव्यञ्जनमपि यदि ड इति वदामः तत्र इट् कम्स् अण्डर् द केटगरी आफ् ट वर्ग as well as वर्गीयव्यञ्जनम् and if you say na it comes under the category of mriduvyanjanam so that problem is finished jashtvam is over so there is no possibility of jashtvam anymore na ityukte ta vargasya vargah tadrsham anunasikah api kalu it is both the ta varga as well as anunasika so ta vargah अस्ति चेत् श्रुत्वं भवति खलु वर्गीयव्यञ्जनं तदनन्तरम् अनुनासिका अस्ति चेत् किं भवति अनुनासिकसन्धिः भवति खलु so I will rewrite this one
इदानीं स्पष्टं वा? इदानीं पश्यन्तु, ट इति वदामः चेत् इट् इस् अ ट वर्ग, इट्स् अ वर्गीयव्यञ्जनम् अण्ड् आल्सो अ ट वर्गस्य वर्णः. न इत्युक्ते इट्स् अ त वर्गीयव्यञ्जनम् as well as अनुनासिका. So both the conditions for shtutvam as well as anunasika is met. टकारात् अनन्तरं तकारः, सो ष्टुत्वस्य नियमः अस्ति. वर्गीयव्यञ्जनात् अनन्तरम् अनुनासिकवर्णः, अतः अनुनासिकसन्धेः नियमः अपि अस्ति. द्वयोः सन्ध्योः अवकाशः अस्ति, किन्तु प्रथमः ष्टुत्वसन्धिः एव करणीयः. किमर्थम् इत्युक्ते सूत्रसङ्ख्यायाः आधारेण तदेव प्रथमम् आगच्छति. 41 इति ष्टुत्वमेव प्रथमं भवति, तदनन्तरमेव अनुनासिकसन्धेः नियमः आगच्छति इति कारणात् प्रथमं ष्टुत्वं करणीयम्. ष्टुत्वम् इत्युक्ते कस्य स्थाने आदेशः भवति? तकारस्य स्थाने. तकारस्य स्थाने टकारस्य आदेशः भवति. सो नकारस्य स्थाने नकारः, मूर्धन्यनकारः भवति. अवगतं वा? षड् प्लस् नामानि इति ष्टुत्वं भूत्वा षड् प्लस् नामानि इति मूर्धन्यनकारः आदेशः भवति. This is a second step, ष्टुत्वं. This rule itself is a अपवादस्य अपवादः. This is not a straight rule because टकारात् अनन्तरं त वर्गः अस्ति चेत् ष्टुत्वं न भवति. टकारात् अनन्तरं त वर्गः अस्ति चेत् this the horizontal line towards the left indicates it is an apavada, but it's an apavadasya apavadah kah. If the paravarna is a nama navati nagarim, then shrutvam bhavati. Then apavada doesn't hold good and it shrutvam bhavati. So tat karanat atra shrutvam bhavati. एतावता स्पष्टं वा? मधुमती महोदय अग्रे करोतु. इदानीं षड् प्लस् नामानि पूर्ववर्णस्य अन्तिमवर्णः डकारः अस्ति. परवर्णस्य आदौ नकारः अथवा अनुनासिका भवति. तत्कारणात् अनुनासिकसन्धिः अभवत्. सो डकारस्य स्थाने वर्गपञ्चमः नकारः. षण्णामानि इति भवति. So this is a तृतीयं सोपानं. So पूर्ववर्णः प्रथमं जष्ट्वं भूत्वा टकारस्य डकारः, देन् ष्टुत्वनिमित्तात् परवर्णस्य आदौ विद्यमानस्य नकारस्य नकारः भवति. तदनन्तरं पूर्ववर्णस्य स्थाने डकारः वर्गीयव्यञ्जनं, परवर्णस्य आदौ नकारः इति अनुनासिकवर्णः, अतः डकारस्य पञ्चमवर्णः षण् नकारः आदेशः भवति. षण्णामानि इति भवति. This is the Shastriya Krama. So we have seen if you straight away do the Anunasika here, we will get the wrong answer. We'll get Shan Namani. So we have to follow the order. In between Shtutvam Bhavati, Tadanantaram eva Anunasika Sandhihi Bhavati. Spashtam va etat? Other examples are there? Yeah, asti. Virat Nagari. One more example. अत्र अस्ति. इदानीं पश्यतु. विराट् नगरी. भवती एव करोतु. विराट् नगरी प्रथमं किं भवति? विराट् नगरी ज्येष्ठं भूत्वा विराट् नगरी इति. विराट् नगरी. सो ज्येष्ठं अनन्तरं Virad Nagari. Then Shtvam. Takara. Dakaratanantaram nakarah. Atrapi nagari iti asti. Nama nagati nagari. So Shtvam will happen. Shtvam will happen. What will happen? Na will become Nagari. Virad Nagari. Virad Nagari iti bhavati. Tadanantaram then Anunasika Sandhi.
Sik Sandhau Viranagari. विराण्नगरी इति भवति विराण्नगरी इति भवति Viranagari. एकम् उदाहरणं वदिष्यामि एकनिमिषम् किञ्चित् अवधानेन करोतु सर्वत्र एतादृशः क्रमः भवति इति न यत्र नियमः अस्ति तत्र एव करणीयः नियमः नास्ति चेत् तत्र चिन्तनमेव नास्ति इदानीं का प्रयत्नं करोति लक्ष्मी महोदय करोतु आम् महोदय मधुलिट् नमति जष्ट्वसन्धेः मधुलिड् नमति भवति अनन्तरं ष्टुत्वसन्धेः नमति नगरी नामं नगरी नमति अस्ति so ष्टुत्वा will have ष्टुत्वा भवति so अत्र पश्यतु what are the words नाम नवति नगरीं so स्तुत्वं न भवति स्तुत्वं न भवति तो अनुनासिकसन्धिः भवति ट अण भवति so मधुलिन् नमति भवति मधुलिन् नमति इति एव भवति मधुलिन् नमति इति भवति अत्र जष्ट्वं तदनन्तरम् अनुनासिकसन्धिः एव न तु ष्टुत्वस्य कारणं न भवति सो अत्र नियमः अस्ति वा इति प्रत्येकस्य सोपानस्य आदौ परिशीलनं करणीयं तदनन्तरं कुर्मः चेत् स्पष्टं भवति This is the order. There is generally Shutva don't come in between because it is something to do with the cha. Generally, I have not seen anything like that. I don't know whether there is some combination existing or not. Mostly this Jashtva and Anunasika, they go together. And in between, sometimes Shutva will also happen. Akila Mahadaya, data overload. भवती एकः पूर्वमेव पठितवती खलु एतत् so किञ्चित् सावधानेन पठतु so I think this षड् नामानि these are very so if you are clear with the shtutvasya apavada then it will become clear this does not happen mostly anunasika sandehe purvam jashtvam bhavati mostly sometimes if there is a the matching in between then the shtutvam will also happen in that case after shtutvam anunasika will happen that will come by practice they are the very viralaha padani eva tadrisham asti Mahoday, that arrow figure where anunasika here is there some statement written over here no no statement atra nasti I think it is in the homework only no Mahoday, can you please write in one line here just below that this not happening like this so that is available in the 35th page of ta vargasya shakare pare so ta vargasya shakare pare shtutvam na bhavati just these these two three lines needed so that when we go through the slide and revise it becomes easy Mahoday na bhavati then ta vargat nama navati nagarin varjayitva padanta ta vargat that I will write after checking here ta vargat parasya sakarasya shtutvam na bhavati so it is actually given as a rule together ta vargat anantaram sakarah asti chet na bhavati परस्य सकारस्य ष्टुत्वं न भवति त वर्गात् अनन्तरं नामनवति नगरीं विगाय ट वर्ग वर्जयित्वा पदान्त अत्र पदान्तात् इति अपि विशेषणमस्ति पदान्तात् इत्युक्ते पदमध्ये अस्ति चेत् भवति
So I'll check and I'll write it clearly. This want to is very confuse, no? helpful, Mahoday. Yeah, This is very write it. helpful. Yeah. I think in the homework I have written the notes. I'll copy and paste Yes, it. Mahoday. In homework you have already written. No. I'll copy the same and I'll put it here. Because it will be confusing if I write like this. Whatever is there in the book, I'll do that. Astu. Kimapi prashnaha santi va? Mahoday, one more doubt. You say padante. Does it mean before you used to say one padam, one proper padam? Is that the meaning or? Padante ityukte padasya padam ityukte padam ityukte that which gives a meaning. That is a padam. Atra hare iti padam, pale vadane iti padam, gai nai ityadi padam nasti. तादृशं ने गमे एते अपि पदानि नास्ति. इत्युक्ते नयति इत्यस्य in the formation of the word nayati, this ne plus ati is an intermediate step. Like we saw, no? In Shan Namani there are 3 steps involved. One of the intermediate step is this one. Gai plus ati or ne plus ati. This is pratyaya. Like whenever we come across this pratyaya, it will be nityam. Remember that. So if it is padante means it will be optional, vikalpa. When a pratyaya is involved, then it means it is in the process of the formation of the word. Then in that case it is apadante, then it is nityam. That is why chinmayam, tan matram, they are mayam and matra are pratyayas like ati, aha, they are also pratyayas. So atra nityam bhavati. Sandhihi nityam bhavati. Yatra pratyayasya yojanam bhavati tatra nityam bhavati. Padante ityukte end of the word asti chet atra vikalpena bhavati. Astu Mahoday. So as Madhumati ji told, it might be a overload today because Anunasika and too many things. If you are not able to understand this step, please leave it. We will come again wait later after some time. After 2 weeks, we will revise this again. Once you are thorough with the Anunasika, then we'll go to the steps of this particular word. Now focus only on this Jashtva plus Anunasika. Then later we'll go to the intermediate steps Shtutva. अस्तु. हर्षा महोदय कृपया शान्ति मन्त्रं वदतु. ॐ सहनाववतु सहनो भुनक्तु सह वीर्यङ्करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे. ॐ शान्ति शान्ति शान्ति. हरि ओम्. नमो गुरुभ्यो नमः. धन्यवादाः.